शिव अपराधस्तवः शम्भो शङ्कर शान्त शाश्वत शिव स्थाणो भवोमापते भूतेश त्रिपुरान्तक त्रिनयन श्रीकंठकान्तक शर्वोग्राभय भर्ग भीम जगता नाथाक्ष श्रीनिधे रुद्रेशान महेश्वरेश्वर महायोगीश तुभ्यं नमः। स्वामिन सर्वजगद्गुरो हर महालीलाक्षमाक्षेत्रस चिद्रूपाखिल भूत भागजगता नाथ प्रपन्नार्तिः पापघ्ना शुभ पाशदुख बहिर्भक्तिष्ट ज्ञानद श्रीदातर्क्य षडन मोक्षण महायोगीश तुभ्यं नमः। क्रूरं कष्टतरं विनष्ट हृदयं भ्रष्टं शठं निष्ठुरं निर्लज्जं कृपणं कृतघ्नम् अशुचिं बहवाशिन हिंसकम् आशापाशशतप्रबद्धमनसं दुष्कीर्तिभाजं जड कारुण्याकरवारिधे भव पितर्दोषाकर पाहि मां मूर्खं बालमतिं स्वधर्मरहितं धर्मार्थहीनं खलकामान्धं क्षणिकं कदर्थनपरं दौशील्यजन्मस्थलम् अज्ञं लुब्धमसत्यनिष्ठमधमं प्रज्ञायशोवर्जितं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां क्षुद्रं दुर्भगमल्पसत्त्वमलसं भग्नव्रतं रागिणं भीरुं डाम्भिकं ईर्षकं व्यसनिनं पापात्मकं सूतकम् आधिव्याधिनि पीडितं जडधियं सद्भिः सदा निन्दितं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि माम् आकाङ्क्षाश्रयमार्यवर्तिविमुखं क्षीणं गुणद्वेषिणं धूर्तं दुर्गुणमत्यशुद्धहृदयं सर्वत्र सन्देहिनं दीनं पापार्थ समस्त विषयेष्वासक्तमन्यायिनं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि माम् अश्रद्धं गतपौरुषं कुपथगं जाज्वल्यमानं तृषा संसारार्णवमग्नमुर्मितरलं नीचप्रियं निर्दयं वैराग्यानतिदानयोगनियमद्वेष्टारमुन्मादिनं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां द्वन्द्वग्रस्तसंस्तवृत्तिकुशलं सत्सङ्गविद्वेषिणं दुस्सङ्गप्रियमप्रतिष्ठवचनं कामातुरं तस्करं शैवज्ञानपराङ्मुखं खलजन व्यापारपारङ्गतं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां दुर्मत्याव मतिप्रवृद्धरजसं सद्वृद्धसेवारिपुं सद्धर्मेष्वसमुत्सुकं गुरुजने मान्येषु चात्युद्धतं शिष्टाशिष्टकर्प्रियं च सत्तं दुष्टस्य तुष्टिप्रदं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां स्वप्नेऽप्युत्तमगन्धपुष्पनिकरैरिषार्चनावर्जितं ध्यानाध्यानविचारणागुणरिपुं तुच्छं मदोच्छृङ्खलं दारिद्र्यास्पदमात्मवैरिवशगं तापत्रयस्याश्रयं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि माम् आत्मातिस्तुतिकारिणं परमहानिन्दाकरं निन्दितं लुण्टाकं पतितं विपर्ययगतस्वान्तं सदा याचकं व्याक्रोशाद्विहतस्वकार्यनिचयं सर्वापदां सञ्चयं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां कृत्याकृत्य विचारवर्जितं तिं व्रात्यं महावञ्चकं दुर्बुद्धिं मद्मानमत्सर्निधिं दुर्वृत्तवृत्त्याश्रयं मिथ्याज्ञानिनमार्यकण्टकमल लोकत्रयदूषितं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां दुष्कर्म प्रचये प्रहृष्टहृदयं क्लेशैश्च सम्पीडितं चार्वाकं कुमतिं कुचेलमलसं कार्पण्यनिम्नस्थलं भार्यापुत्रगृहादिसक्तं न सं गाम्भीर्यधैर्च्युतं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां चित्तक्षोभकरं कलङ्कहृदयं शोकास्पदं लोलुपं सारासारविचारहीनमनसं नीचप्रियं नीरसं मत्तोन्मत्तनिकृष्टनष्टचकितं शून्यं हृदालापिनं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि माम् आत्मज्ञानविहीना मात्मविमुखं सर्वात्मभावद्विषं सङ्कल्पैर्बहुभिर्विभिन्नहृदयं दैत्यप्रसक्तं सदा मर्माविद्वचनं कठोरहृदयं मित्रद्रोहं चुम्बकं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां वेदोक्ताचरणा शिवात्मचरितं स्वेच्छाप्रवृत्तिं सदा सच्छास्नेष्वपरागिणं प्रियतमालक्ष्मी गुणावेष्टितं दाक्षिण्यप्रतिपन्नताविरहितं। स्वार्थैकदृष्टिं सदा कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। सत्यत्यागद्याक्षमाशमदमाद्यर्थानभिज्ञात्मकं देवब्राह्मणगोव्रजातिथिपितृज्ञानात्मकापूजकम्। विश्वस्तेष्वपकारवञ्चनपरं मैत्रेयपुं दुर्जनं कारुण्याकरवारिधे भव पितर्दोषकरं पाहि मां। कृत्वा धर्मन्तिं कथञ्चित् परः को मत्समोऽस्मिन् भवेत्। दित्येवं बहुजल्पिनं कुपुरुषं भ्रान्त्याश्रयं राक्षसं दृष्टादृष्टसुखैषिणं बत मुदा मुक्त्वा शिवाराधनं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि माम्। मार्जालाखुबकाश्वकुक्कुटपिक्रोडाहि वृत्तिं सदा तीर्थध्वाङ्क्षमनर्थकं परसुखे सन्तापिनं दुस्सहं त्यक्तोपायं मे काङ्क्षिणमहो शुण्ठं च चोरोपमं कारुण्याकरवारिधे भव पितर्दोषाकर पाहि माम्। अस्पृश्यं विकलं कुधैर्यं खिले दोषे स्वकीये गुणं पश्यन्तं चलमात्मकार्यनिरतं पूज्यं विषादात्मकं चिन्ताशोकपरीतचेत्समल सर्वाशुभानां पदं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। दुष्पूरस्वककुक्षिपूरणपरं भारं भुवः केवलं दासी मेषखरस्वभावमपटुं सम्मान्ये भाजने रिक्तं बालकदीर्घसूत्रिणमलं कृच्छल्यशीलं सदा कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि भाम्। अत्यादेशिमुत्तमस्थितिमतां सन्त्यागिनं नास्तिकं रन्ध्रान्वेषणमन्धमूकबधिरं शम्भोस्तु विश्वात्मनः। माहात्म्यश्रवणस्तुतीक्षणविधौ माहेश्वरा वत्सलं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। दुष्कार्यालघुभारवाहनपशुं तृष्णातृणग्राहिणं संसारार्णवदुःखपङ्कपतितं यान्तं सदाधो भृशं स्वत्वाहन्त्वमत्वमोहमकरैराकृष्यमाणं सदा कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। भ्रष्टं सर्वजुगुप्सितं परहितव्याघातिनं तामसं सम्भ्रान्तं चपलं विधानविहितव्यापारविद्वेषिणं शम्भो त्वत्पदभक्तिहीनमदृढं सम्मूढमात्मद्विषं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। ज्येष्ठावासमतिप्रमादितमतिं क्षुत्तज्जराद्यर्धितं स्वप्नेऽप्यन्यपरोपकाररहितं सर्वाहितं दुर्लभं लोके सत्परिहार्य निन्दितमहो दुःखप्रदेशक्रियं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। त्वक्चुक्लान्त्रसिरातनुरुहमयं काराख्यरन्ध्रस्थितं नानापायपतिष्णुकालशिखिना पापच्यमानं भृशं दृष्ट्वापि स्वकलेवरं कृशतरं तत्रापि रक्तं पशुं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। किं वाचा बहुविस्तरेण भगवन्मत्सन्निभो भूतले नाभुन्नास्ति च नो भविष्यति पुमान् निर्भाग्यचूडामणिः। तस्मादीदृशमात्मवञ्चकमहो त्रैलोक्यचूडामणि कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। सर्वश्रेष्ठ गुणैकभाजन विभो सत्त्वोत्तमेषुत्तमा सङ्ख्ययावगुणैकभाजन्मलं कष्टातिकष्टक्रियम्। श्रीशाश्रीशमतीन्द्रियेन्द्रियवशं निस्सङ्गिनं सङ्गिनं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। विण्मूत्रकृमिमांस शोणितमयं मेदोस्थिमज्जात्मकं निर्गन्धैकनिधिं जरापरिगतं मातादिदोषात्मकं दृष्ट्वा तु स्वशरीरमत्र तु सदा वैराग्यहीनं पशुं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। विष्ठामूत्रकुजन्त्वनिष्टं शुभं स्वाभाव्यतो नश्वरं कृष्णक्षेण्यविशूचिकाज्वरशिरःशूलादिरोगास्पदं ज्ञात्वा तु स्वशरीरमत्र तु सदा वैराग्यहीनं पशुं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। पङ्गुत्वान्ध्यजरित्व मौर्ख्यखल्पाबाधिर्यजन्मस्थलं क्लेद्यच्छेद्य विशोष्य दाह्यकृशतास्थौल्यस्वभावात्मकं सम्पश्यन्नपि दोषमत्र तु सदा सम्प्रीतियुक्तं पशुं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। देहक्षालनलेपनादिविधिना संस्पर्शयोग्यं त्वचा छन्नं क्लिन्नमहार्णं व्रणमुखैर्नित्यं स्रवन्तं मलं दृष्ट्वाप्यविरागिणं च नरके शूनं सरागं पशुं कारुण्याकरवारिधे भव पितर्दोषाकरं पाहि मां। इति अपराधस्तवः सम्पूर्णः।